आयुष्य मन्त्रम् हरिः ॐ मा आयुषियं भरचसि अघोरायस्पोघमोद्भेदम् मा एदघो हिरण्यं वरचस्वजयेत्र्यायाभिषता धूमाम् नातधरक्षाघोषेणभिषाचास्तरन्ति देवान् मोजः प्रथमज्जघो ह्येतदा जो बिभरति दाक्षायणघो हिरण्यघो स देवे घुक्रणुते दीर्घमायोः शामानुख्यै घुक्रणुते दीर्घमायोः जदा बध्नन्दाक्षायणा हिरण्यघोषतानि कायासु मानश्यमानाः तन्मा बध्नामिषतशारदायुगमान् जरदष्ठर्जधाम् तं पदनेभिरनु गच्छेमदेवाः पुतरैर्भ्रातृभिरुतवा हिरण्यैः नागङ्गृभणानाः शुक्रे तश्यालोके त्रुतेये पृष्ठे अधिरोचाने देवाः रोगा न शेषानपहंसि तुष्टा हृष्टा तु कामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणाम् त्वामाश्रिताह्याश्रयतां प्रयान्ति असवद्धामाबलिर्व्यास हनुमाश्च विभीषणः कृपा परशुरामश्च सप्तैते चिरजीविनः सप्तैतान् संस्मरे नित्यं मार्कण्डेयमधाष्टमम् जिवेदवर्षशतं साघ्रम् अपमृत्यो विवर्जितः मृत्युञ्जय महादेवत्राहि मां शरणागतम् जन्म मृत्यो जरा व्याधिर्पीडितं कर्म बन्धनैः ॐ भूर्भुवः स्वः अश्वत्थाम बलिर्व्यास पर्यन्त हनुमन्त विभीषण समेत मार्कण्डेय कृपा आयुषस्य भक्त्यादि फल प्राप्तिः आयुषस्य अभिवृद्धिरस्तु ॐ शान्तिः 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 सुशान्तिरभवतु।